अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्वः आरभ्य अनादिनिधनं ब्रह्म अपि वदतु। सोऽपि मङ्गलश्लोकः अस्ति। कियत्पर्यन्तम् अभवत् अस्माकं? 14 कारिका आरब्धवन्तः। तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते इति कारिका। मम ये तत्र भवन्तः एतदपि किञ्चित् पाठान्तरं कण्ठस्थीकरणं कुर्वन्तु एतेषां श्लोकानां, तर्हि लाभाय भवति। तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं ज्ञानम् अधिविद्यं प्रकाशते इति अस्माभिः उक्तं। तर्हि तत्र तस्य अन्वयक्रमोऽपि मया प्रतिपादितः। तद्वारम् अपवर्गस्य वाङ्मलानां तद् अपवर्गस्य द्वारं भवति इति उक्तं। तद् नाम किमस्ति? व्याकरणागमम् इति उक्तं। व्याकरणागमः अपवर्गस्य द्वारं भवति, द्वारः भवति, मोक्षस्य उपायः भवति इत्यर्थः। अपवर्गो नाम मोक्षः। वाङ्मलानां चिकित्सितं, वाङ्मलानां चिकित्सितम् इति उक्तं। वाङ्मलानां चिकित्सितम् इत्युक्ते वाग्दोषाणां प्रतिविधि परिहारः इत्यर्थः, चिकित्सा इत्यर्थः। पुनः सर्वविद्यानाम् अपवित्रं च भवति, सर्वा विशिष्टं भवति। तावदुक्त्वा इदानीं किञ्चित् तस्य विवरणम् अस्माभिः करणीयमस्ति। तद् वयं पश्यामः इदानीं। तत्र प्रथमं तु अपवर्गस्य द्वारम् इति उक्तं। तस्य किञ्चित् विवरणं कुर्मः। तत्र कथं भवति अपवर्गस्य द्वारम्, अर्थात् मोक्षद्वारं कथं भवति एतत् इति विषये वदति। तत्र अस्माभिः पूर्वमेव उक्तमस्ति, शब्दतत्त्वमेव अस्ति परब्रह्म, तत्पूर्वमेव उक्तं। तर्हि तत्र श्रवणेन्द्रियगोचराः बेस् तत्त्वं किमस्ति? शब्दतत्त्वमेव परब्रह्म। तत्र पुनः किं वदति? श्रवणेन्द्रियगोचरः, तत्र किं शब्दः भेदः नास्ति। भेदः इव दृश्यते शब्दे, भेदः इव दृश्यते। कथं दृश्यते? वर्ण, पद, वाक्यम् इत्यादि निश्चितक्रमेण दृश्यते। तत्र एकवर्णः भवति, वर्णाः भवन्ति, पदानि भवन्ति, तत्र पुनः वाक्यानि भवन्ति। वस्तुतः ध्वनेः उपयोगेन वयं शब्दम् अवगन्तुं शक्नुमः इति अस्ति। इत्युक्ते शब्दस्य भागः शब्दे ध्वनिः नास्ति, ध्वनिः भिन्नमस्ति। ध्वनिद्वारा शब्दस्य अवगमनं भवति। यदा तस्य कृते तस्य निमित्तम् उदाहरणं भवति, तत्र यदा वयं वदामः स्फटिकस्य पार्श्वे स्थापयामः, तर्हि कथं भासते? रक्तं स्फटिकम् इति भासते, रक्तं स्फटिकम् इति भासते। वस्तुतः स्फटिकं रक्तम् अस्ति वा? नास्ति, स्फटिकं रक्तं नास्ति। तत्र केवलं किम् अस्ति? वर्णपदवाक्यानाम् इव तत्रापि जपाकुसुमे वर्तमानस्य वर्णस्य प्रतिबिम्बः भवति कुत्र? स्फटिके। एवमेवं वस्तुतः तत्र रक्तवर्णः नास्ति चेदपि रक्तवर्ण इव दृश्यते इव अत्रापि वर्ण पद वाक्य रूपेण यः क्रमः भवति
तद् क्रमेण किं भवति तत्र शब्दस्य श्रवणगोचरत्वं भवति शब्दः ध्वनिद्वारा कुत्र भवति अस्माकं श्रवणगोचरः भवति ध्वनिद्वारा अन्यथा वयं अन्येषां मनसि किमस्ति इति वयं कथम् अवगन्तुं शक्नुमः तस्य मनसि कः विचारः चलति इति तद् वयं कथम् अवगन्तुं शक्नुमः तद् अवगन्तव्यं चेत् एक एव उपायः वैखरी इति उपायः भवति तेन उपायेन तत्र किं भवति श्रवणगोचरं भवति ध्वनि वस्तुतः स ध्वनिः किं नास्ति तद् वस्तुतः शब्दस्य भागः नास्ति तद् केवलं किमस्ति तत्र तद् शब्दम् अन्यत् किमपि नास्ति शब्दम् अवगन्तुम् अतः शब्दस्फोटः इति उच्यते तदग्रे प्रतिभाति शब्दम् अवगन्तुं साक्षात् शब्दस्य अवगमनाय कश्चन उपायः एषः इति तर्हि तत्र क्रमरहितस्य स्वच्छन्दस्य शब्दात्मनः व्याकरणज्ञानेन यस्य मनः पवित्रीकृतः भवति सः अवगन्तुं शक्नोति इत्यर्थः तदेव वयं पूर्वमेव उक्तवन्तः महता देवेन नः साम्यं स्यादित्यध्येयं व्याकरणं महता देवेन इत्युक्ते परब्रह्मणा शब्दब्रह्मणा सह मम सायुज्यं भवतु इति कृत्वा अध्येयं व्याकरणम् इति कः तत्र परशब्दब्रह्मणा सह सायुज्यं प्राप्तुं शक्नोति यः किं तत्र व्याकरण अध्ययनेन पवित्रीकृतचेतसा भवति सः कर्तुं शक्नोति अन्यः कर्तुं न शक्नोति तत्र वयम् अहम् एतद् वदामि किं तत्र महाभाष्यस्य पश्पशान्निके तत्र व्याकरणाध्ययन प्रयोजने तत्र वदति भद्रैषा एकं वाक्यं स्मरतु भद्रैषा लक्ष्मीः निहिताधिवाची इति एकवाक्यमस्ति महाभाष्यस्य पश्पशान्निके एकं वाक्यमस्ति भद्रैषा लक्ष्मीः तत्र किं भवति निहिताधिवाची वैयाकरणानां जिह्वायां किं भवति लक्ष्मी अधिवसति इति वदन्ति भद्रा एषा लक्ष्मी कुत्र अधिवसति भद्रेषा लक्ष्मीः निहिता कुत्र अधिवाची इति इत्युक्ते कल्याणरूपिणी लक्ष्मी कुत्र अधिवसति वैयाकरणानां जिह्वाग्रे अधिवसति अहम् उक्तवान् महाभाष्यस्य पश्पशान्निके तथा उच्यते महाभाष्यस्य पश्पशान्निके एवम् उच्यते तत्र एवमस्ति वैयाकरणानां जिह्वाग्रे भद्रालक्ष्मीः भवति इति अस्ति तेन किं भवति तेन कारणेन व्याकरणं मोक्षसाधनमस्ति इति तस्य आशयः तर्हि प्रथमस्य पश्यतु तद्वारम् अपवर्गस्य द्वारं तस्य विवरणं कृतवान् तद्वारम् अपवर्गस्य तद् इत्युक्ते व्याकरणागमः अपवर्गस्य मोक्षस्य द्वारम् इति उक्तम् द्वितीयं विवरणं कृतं वाङ्मलानां चिकित्सितम् इति अस्ति द्वितीयं विशेषणं किमस्ति वाङ्मलानां चिकित्सितम् वयं जानीमः शरीरे कश्चन रोगः भवति चेत् आयुर्वेदादि चिकित्सया वयं तस्य परिहारं कर्तुं शक्नुमः परन्तु किमस्ति उच्चारणरूपस्य वाङ्मलस्य परिशीलनं वाङ्मलस्य किं भवति वाङ्मलस्य परिष्कारः तद् कथं कर्तुं शक्नोति इति विषयः उच्चारणरूपस्य वाङ्मलस्य तत्र वाग्दोषः वाङ्मलमस्ति यदा अहं पूर्वमेव उक्तवान् यथा वयं जानीमः यदा उच्चारणदोषेण
उच्चारणं यदि सम्यक् न भवति कदाचित् किं भवितुम् अर्हति तत्र उपकारापेक्षया अपकारः भवितुम् अर्हति अपकारः भवितुम् अर्हति भवन्तः जानन्ति तद् वयं महाभाष्यस्य पुष्पशालिके पठितवन्तः यथेन्द्रशत्रुस्वरतोपराधात् इति भवन्तः जानन्ति तां कथां यदा इन्द्रस्य शत्रुः यस्य वृत्रस्य पिता तुष्टा यागं कृतवान् इति कथां भवन्तः जानन्ति तुष्टा यागं कृतवान् इन्द्रशत्रुर्वर्धस्व इति उक्त्वा यागं कृतवान् इन्द्रशत्रुर्वर्धस्व इति यागं कृतवान् तर्हि किं जातम् इन्द्रशत्रुर्वर्धस्व इति यागं कृतवान् तत्र उच्चारणदोषः जातः भवन्तः तां कथां जानीयात् कदाचित् तत्र आद्योदातः आद्य प्रकृति पूर्वपद प्रकृतिस्वरः इति भवति अनन्तरम् अन्तोदात्तः इति भवति पूर्वपद प्रकृतिस्वरः भवति चेत् षष्ठी तत्पुरुषः भवति अन्तोदात्तत्वं भवति चेत् बहुव्रीहि समासः भवति केवलं स्वर उच्चारणे भेदः तत्र शत्रुः नाम शातयिता हन्ता इत्यर्थः इन्द्रस्य शत्रुः अर्थात इंद्रस्य हंता इंद्रस्य शातयिता इति षष्ठी तत्पुरुषः इंद्रः हंता यस्य सः इति बहुव्रीहि समासः अन्तोदातः भवति चेत् बहुव्रीहि समासः पूर्वपद प्रकृतिस्वरः भवति चेत् तत् षष्ठी तत्पुरुषः भवति वक्तव्यमासीत् षष्ठी तत्पुरुषः इंद्रस्य हंता इंद्रस्य शातयिता इति परन्तु यदा स्वरपरिवर्तनेन उच्चारणे किं जातम् उच्चारणे तत्र किम् भवति बहुव्रीहि समासः जातः बहुव्रीहि समासेन किं जातम् इन्द्रः शातयिता यस्य इंद्रः शातयिता यस्य अर्थात इंद्र जिसको मारेगा ऐसा इति तादृशः पुत्रः जातः तादृशस्य पुत्रस्य उत्पत्त्या किम् अभवत् वृत्रः जातः वृत्रस्य मरणम् इन्द्रस्य हस्तेन अभवत् तर्हि वाङ्मलम् एतदेव वाङ्मलम् इति वाग्दोषः उच्चारणदोषः तर्हि उच्चारणदोषेण किं भवति तद् वाङ्मलेन किं भवति व्याकरणज्ञानं विना तदा अपशब्दानां प्रयोगेण तत्र किं भवति तत्र यत्र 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 वयं भवतां श्रेयः तु न भवति इति आशयः तर्हि वाङ्मलानां चिकित्सितम् इति वाङ्मलानां निष्कासनाय वाचः शुद्धतायै किम् आवश्यकम् इति व्याकरणम् आवश्यकम् इति वाङ्मलानां चिकित्सितम् तत्र यदा यदा तत्र इममस्ति भवन्तः जानन्ति तस्य एकम् उदाहरणं शुचिः ऊर्म्याम् इति एकम् उदाहरणं महाभाष्ये पुष्पशाण्डिके दत्तमस्ति वयं जानीमः यदा यदा मूर्तीनां निर्माणं भवति मूर्तिनिर्माणं यदा भवति तत्र मूर्ति आकारं कृत्वा यः शिल्पी सः किं करोति इत्युक्ते तं मूर्तिम् अग्नौ स्थापयित्वा ज्वालयति तर्हि किं भवति इत्युक्ते मूर्तौ तत्र लघु लघु सुशिराणि भवन्ति तत्र तेन द्वारा अन्तः अग्निः गच्छति अन्तः अग्निः गत्वा तत्र यत्किमपि मालिन्यमस्ति तस्यां मूर्तौ तत्सर्वं ततः निष्कासयति एतद् कुत्र उक्तमस्ति महाभाष्यस्य पुष्पशालिके एतद् उदाहरणं दत्तमस्ति भवन्तः तद् द्रष्टुं शक्नुवन्ति तर्हि किं भवति अग्निः यथा तत्र ऊर्मि इति सूक्ष्मरूपेण सुशिराणि भवन्ति तेन अन्तः गत्वा तत् पूर्णं शरीरं तत् मूर्तिशरीरं यदा शुद्धं करोति पवित्रं करोति तद्वत् व्याकरणशास्त्रमपि किं करोति अस्माकम् अन्तः गत्वा अस्माकम् अन्तःकरणे यद् अज्ञानकल्मषमस्ति तस्य अज्ञानकल्मषस्य किं करोति तस्य नाशं करोति इत्यर्थः तत् पूर्णम् अज्ञानं नाशयति इत्यर्थः तदेव वस्तुतः यदा भाषासम्बन्धी अज्ञानं नाशयति इत्यर्थे एतद् वाङ्मलानां चिकित्सितम् इति द्वितीयं विशेषणं तत्र तर्हि अपवर्गस्य द्वारं व्याकरणम् अनन्तरं वाङ्मलानां चिकित्सितम् इदानीं तृतीयं विशेषणमस्ति सर्वविद्यानां तत्र अपवित्रं सर्वविद्यानाम् इति उक्तं
पवित्रं सर्वविद्यानां तद् विशेषतया वक्तव्यं नास्ति सर्वासु विद्यासु सर्वविद्यासु किं भवति सर्वविद्यानां पवित्रम् इति अर्थात् सर्वासु विद्यासु अपेक्षया श्रेष्ठम् इति पश्यतु तत्र एकः श्लोकः प्रसिद्धः पुरातन आचार्यैः उक्तं यदाहु आप पवित्रं परमं पृथिव्याम् अपां पवित्रं परमं च मन्त्राः तेषां च सामृग्यजुषां पवित्रं महर्षयो व्याकरणं निराहुः इति उक्तमस्ति अर्थात् जगति प्रपञ्चे जलमिति पवित्रम् आपः पवित्रं परमम् अपां पवित्रमस्ति मन्त्राः तथा आपः पवित्रं परमं पृथिव्याम् अपां पवित्रं परमं च मन्त्राः तेषां च साम्यक् ऋजां यजुषां तत्र सामर्यजुषां तदोपि पवित्रमस्ति व्याकरणम् इति आहुः तर्हि तत्र तदेव तत्र वस्तुतः सर्वविद्यानां पवित्रम् इत्यस्य सः श्लोकः किञ्चित् सर्वदा स्मर्तव्यः व्याकरणविषये तत्र आपपवित्रं परमं पृथिव्याम् अपां पवित्रं परमं च मन्त्राः तेषां च सामृग् यजुषां पवित्रं महर्षयो व्याकरणं निराहुः इति विद्या इति तत्र एवं सर्वविद्यानां पवित्रं तत्र किमस्ति सर्वविद्यानां पवित्रम् अनन्तरं किमस्ति अधिविद्यं प्रकाशते इत्यस्ति अधिविद्यं प्रकाशते इत्युक्ते अधिविद्यम् इत्युक्ते किमस्ति अधिविद्यम् इत्युक्ते अर्थात् सर्वेषामपि शास्त्राणाम् उपरि इत्यर्थः अधिविद्यं सर्वासु विद्यासु प्रकाशते स्वीक्रियते कारण व्याकरणेन विना का विद्या यदि व्याकरण ज्ञानं नास्ति अन्येषां शास्त्राणाम् अध्ययनं कथं कर्तुं शक्नुमः वयं यदि वयम् अवगन्तुमेव न शक्नुमः व्याकरण ज्ञानं नास्ति तर्हि अन्यत् किमपि वयम् अवगन्तुं न शक्नुमः कस्यापि शास्त्रस्य अवगमनाय व्याकरणं तु अत्यन्तम् अनिवार्यमस्ति व्याकरणज्ञानं विना कामपि विद्याम् अधिगन्तुं न शक्नोति कारण भवन्तः पदवाक्यानाम् अवगमनं विना अन्वयकरणं विना कथम् अवगन्तुं शक्नुमः वयं तेन कारणेन वदति अधिविद्यम् इति अधिविद्यम् इत्युक्ते किमस्ति अधिविद्यम् इत्यस्य अर्थः अधिविद्यम् इत्युक्ते सर्वासु विद्यासु श्रेष्ठम् इति तस्य कारणं स्पष्टं किं कारणमस्ति सर्वमपि शास्त्रं व्याकरणश्च नास्ति चेत् अशास्त्रम् अन्वयं कर्तुं न शक्नोति अन्वयं कर्तुं शक्नोति चेत् शास्त्रेण किं प्रयोजनमस्ति यदा वयं पश्यामः गर्दभः अस्ति गर्दभस्य उपरि एकभाण्डे मलिनं वस्त्रं स्थापयेत् अथवा गर्दभस्य उपरि एकभाण्डे कुङ्कुमं स्थापयेत् गर्दभस्य कः भेदः अस्ति गर्दभस्य तद् अवगन्तुमेव न शक्नोति न तत्र उपरि मालिन्यं वस्त्रमस्ति वा अथवा उपरि कुङ्कुमं स्थापितमस्ति वा सः कथम् अवगन्तुं शक्नोति तद् अवगन्तव्यं चेत् तादृशं ज्ञानम् आवश्यकं तादृशं विवेकज्ञानम् आवश्यकं तन्नास्ति तद् व्याकरणस्य महत्त्वं नाम तदस्ति व्याकरणस्य महत्त्वम् आचार्यः प्रतिपादयति कस्यापि विद्यायाः आधारः शास्त्रस्य आधारः व्याकरणं तदेव अधिविद्यम् इति आचार्यः कथयति अधिविद्यं प्रकाशते इति कारण सर्वाणि शास्त्राणि किं भवति सर्वाणि शास्त्राणि प्रकाशते एतया विद्यया तदेव अपभ्रंश प्रयोग अभावाय अपेक्षते इति यावत् तर्हि अत्र सर्वेषां पदानाम् इदानीं विवरणं जातमस्ति सर्वेषां तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते इति अस्ति अधिविद्यं प्रकाशते
तर्हि पुनरेकवारं वयं कारिकां पठित्वा वयम् अग्रे गच्छामः। सारांशः एवमस्ति श्लोकस्य। व्याकरणशास्त्रम् अपवर्गस्य द्वारमस्ति। अनन्तरं पुनः वाङ्मलानां चिकित्सितमस्ति, वाग्दोषाणां चिकित्सितमस्ति, सर्वविद्यानां पवित्रमस्ति, अधिविद्यं प्रकाशते, अधिविद्यारूपेण प्रकाशते इति व्याकरणस्य अपरमेकं महत्त्वम् आचार्यः प्रतिपादितवान्। तदेव तत्र पुनः अग्रे तदेव इदं परम् अग्रे पुनः गच्छति अग्रे। तर्हि एतं श्लोकं वयम् एकवारं पठित्वा वयं जानीमः। पुनरपि एकवारं प्रकरणम् अहं वदामि। 12तमकारिकातः आरम्भः जातः, 11तमकारिकातः आरम्भः जातः, 22तमकारिकापर्यन्तं व्याकरणस्य प्रयोजनानि प्रतिपादयति। अग्रे गच्छामः। एतं श्लोकं पठामः। तद्वारमपवर्गस्य वाङ्मलानां चिकित्सितम् पवित्रं सर्वविद्यानां पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते। अधिविद्यं प्रकाशते। अग्रिमः श्लोकः। पश्यतु, अत्र श्लोकः इत्यपि वक्तुं शक्यते, कारिका इत्यपि वक्तुं शक्यते। यथार्थजातयः सर्वा यथार्थजातयः सर्वा शब्दाकृतिनिबन्धनाः तथैव लोके विद्यानाम् एषा विद्यापरायणम्। पुनरेकवारं पश्यामः। यथार्थजातयः सर्वा शब्दाकृतिनिबन्धनाः तथैव लोके विद्यानाम् एषा विद्यापरायणम्। योग्यं पदच्छेदं कुर्मः। यथा अर्थजातयः सर्वाः शब्दाकृतिनिबन्धनाः तथैव लोके विद्यानाम् एषा विद्या किमस्ति? एषा विद्या परायणम् इति अस्ति। पदानि पश्यन्तु एकवारं। यथा अर्थजातयः सर्वाः शब्दाकृतिनिबन्धनाः तथैव लोके विद्यानाम् एषा विद्या परायणम् इति अस्ति। आचार्यः अत्र एकस्य संशयस्य परिहारं कर्तुं प्रयत्नं करोति। पश्यतु, तत्र एवमस्ति, एवं वेदान्तेषु एवमुच्यते। यस्य मोक्षमार्गः मोक्षस्य कृते परब्रह्मज्ञाननिमित्तं तत्र उच्यते श्रोतव्यः श्रुतिवाक्येभ्यो मन्तव्यश्चोपपत्तिभिः इति तत्र श्रुतिवाक्यमस्ति। यः श्रुतिवाक्येभ्यः श्रोतव्यः श्रवण मनन निदिध्यासितव्यो वा इति। आत्मा अरे वा द्रष्टव्यो मंतव्यो निदिध्यासितव्यो वा इति अस्ति श्रुति। किमर्थम्? आत्मज्ञानाय। तत्र किं करणीयमिति वदति? श्रोतव्यः, अनन्तरं किं करणीयं? मन्तव्यः, तदनन्तरं निदिध्यासनं करणीयम्। एवं कृत्वा तत्र परब्रह्मणा सह सायुज्यं प्राप्नोति इति अस्ति। इति वेदादेषु उच्यते, अङ्गीकृतम् अस्माभिः। तत्र प्रश्नः एषः, किम् अस्ति?
तत्र वदति श्रोतव्यः श्रुतिवाक्येभ्यो मन्तव्यश्चोपत्तिभिः इति स्मरणात् श्रुतिवाक्यश्रवणजन्यमेव शब्दब्रह्मज्ञानम् अपवर्गाय फलं व्याकरणजन्यम् इति एकः संशयः। अरे एतदेव अस्माभिः करणीयं खलु। तत्र वस्तुतः परमात्मन विषये सर्वदा स्मरणं करणीयं, निधिध्यासनं करणीयं। तेन किं भवति, तद् शब्दज्ञानाय अलम्, तद् न शब्दब्रह्मज्ञानाय ब्रह्मज्ञानाय अलं पर्याप्तं। व्याकरणजन्यं ज्ञानं किमर्थं? च शब्दश निग्रहाय तदपेक्षा तत्र तु शब्दश तत्र अवगमन शब्दशक्तिग्रहाय अनन्तरम् अपरमपि अस्ति शब्दशक्तिग्रहणाय, शब्दस्य शक्तिग्रहणाय व्याकरणस्य आवश्यकता अस्ति। व्याकरणस्य आवश्यकता अस्ति। भवतां कस्यचित् शब्दस्य संशयः अस्ति, भवतां हस्ते कोशः अस्ति, वयं किं कुर्मः, डिक्षनरी अस्ति, डिक्षनरी स्वीकृत्य द्रष्टुं शक्नुमः। कोशादि उपायाः उक्ताः सन्ति। किमर्थं? कोश वाक्यादि अस्ति, कोश काव्यादि सर्वम् अस्ति। ततः वयं शब्दानां परिचयं कुर्मः। व्याकरणस्य का आवश्यकता अस्ति इति प्रश्नः। तत्र तदुपपत्तेः अतः व्याकरणस्य अपद्वारम् उपपादयन् लौकिकशब्दानुशासनरूपं प्रयोजनम्। पूर्वं किमुक्तम्, अपवर्गस्य द्वारत्वं प्रतिपादितम्। इदानीं वदति लौकिकरूपेण शब्दानुशासनरूपं प्रयोजनं किमस्ति। वस्तुतः महाभाष्ये उच्यते व्याकरणं नाम किम् इति प्रश्नः। एतत् पूर्वम् अस्माभिः उक्तम् अपवर्गस्य द्वारम् इति उक्तम्। तर्हि अयं प्रश्नः आगतः, अरे अपवर्गस्य द्वारार्थं वस्तुतः एतस्य का आवश्यकता? तत्र तु मोक्षाय अस्माकम् आचार्यैः पूर्वमेव उक्तमस्ति, श्रोतव्यः श्रुतिवाक्येभ्यः मन्तव्यो तदा इति सर्वम् उक्तम्। अन्यथा आत्मा अरेवा द्रष्टव्यो मन्तव्यो श्रोतव्यो निधिध्यासितव्यो वा इत्यादिकम् वेदान्तेषु प्रतिपादितमस्ति। ये भवताम् अय्युं ऋलुकेयुं इत्यादिना किं करणीयमत्र, किं कार्यमस्ति अत्र? अनन्तरं शब्दानां परिचयार्थं कोशाः सन्ति खलु, आफ्टर् डिक्षनरी अस्ति, बहु तादृश पुस्तकानि सन्ति अवगमनाय। व्याकरणस्य का आवश्यकता अस्ति इति प्रश्नः। तस्य लौकिकप्रयोजनं किमस्ति इति प्रश्नः। एतेन तत्र लौकिकशब्दानुशासनरूपमपि प्रयोजनमस्ति। केवलम् अपवर्गद्वारमित्युक्ते वयं अपवर्गद्वारत्वम् उपादयन्, पश्यतु, अपवर्गद्वारत्वम् उपपादयन् आचार्यः इदानीं किं करोति, लौकिकशब्दानुशासनरूपं प्रयोजनं प्रतिपादयति। लौकिकं शब्दानुशासनं, व्याकरणं नाम शब्दानुशासनं। व्याकरणेन महाभाष्यस्य आरम्भे, महाभाष्यस्य पस्पशाण्डिकस्य आरम्भे अहं वारं महाभाष्यम् एतदर्थं कारणं वारं वदामि, वाक्यपदीयस्य तद् वस्तुतः किं वदामः, सारः, वाक्यपदीयस्य सारः वस्तुतः महाभाष्यमस्ति। तेन कारणेन महाभाष्यं तु बहुवारम् अस्माभिः स्मर्तव्यं भवति। अत्र विशेषतया पस्पशाण्डिकं। तत्र पश्यतु, महाभाष्यस्य स्टार्टिंग अथ शब्दानुशासनम् एवम् उक्तवान्। अथ शब्दानुशासनम् इति वदति। शब्दानुशासनं व्याकरणं। शब्दानुशासनम् इत्युक्ते किमस्ति? शब्दानाम् अनुशासनम्। अनुशासनं नाम किमस्ति? अनुशासनं नाम तत्र किम् उक्तवान् आचार्यः, अपशब्देभ्यः साधुशब्दान् विविच्य कथयति इति किं शब्दानुशासनम्। अर्थात् यथेष्टम् अपशब्दाः, अल्पाः साधुशब्दाः, तर्हि तेषाम् अल्पानां साधुत्वज्ञानाय अर्थात् अपशब्देभ्यः साधुशब्दान् विविच्य कथयति इति शब्दानुशासनम्। तदेव शब्दानुशासनस्य व्याकरणस्य प्रयोजनं। व्याकरणस्य प्रयोजनं नाम भवति, तदर्थं व्याकरणम् अस्ति। तर्हि तस्मिन् विषये इदानीम् एतया कारिकया आचार्यः प्रतिपादयितुं प्रयत्नं करोति। तत् कथं भवति इति पश्यामः वयम्। एतस्य प्रथमं वस्तु वयं किञ्चित् एतस्य अन्वयार्थं पश्यामः, तदनन्तरं किञ्चित् विवरणं कुर्मः। अधिकविवरणं नास्ति एतस्य कार्ये।
तर्हि शब्दशक्तिग्रहणाय व्याकरणम् आवश्यकं नास्ति। कोशकाव्यादिभ्यः प्राप्नोति इति आशंकां, यदा पूर्वपक्षस्य आशंकां मनसि निधाय लौकिकशब्दानुशासनरूपं प्रयोजनम् आचार्यः अनया कारिकया प्रतिपादयति इत्यर्थः। यथा येन प्रकारेण, यथा इत्युक्ते येन प्रकारेण, यथा सर्वाः अर्थजातयः, सर्वाः अर्थजातयः इत्युक्ते सर्व अर्थजातयः अर्थात् सर्वेषु पदार्थेषु जाति भवति। वयं घटमिति वदामः। घटमिति वदामः चेत् घटः इति एकस्य नाम नास्ति, तत्र शब्दानां लाघवत्वं भवति। घटः इत्युक्ते वस्तुतः तत्र किमस्ति, जातिः अस्ति। घटः इति जातिः भवति। वदामि तस्य कारणं किम्। घटः इति एकवस्तुविशेषं करोति। उदाहरणार्थं मम हस्ते लेखनी त्रयम् अस्ति, एका लेखनी अस्ति। तर्हि एका लेखनी इति केवलं लेखनी इत्युक्ते एषा एका लेखनी वा न। यदि एका लेखनी भवति चेत् मम प्रत्येकस्य कृते लेखनी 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 इति भिन्नं भिन्नं वक्तव्यं भवति। वस्तुतः लेखनी इति वदति तद् वस्तुतः किं भवति, लेखनी इत्युक्ते तस्य वस्तुतः धर्मः, जाति। लेखनी इत्युक्ते भवतां मनसि किञ्चित् चित्रं भवति। घटः इति उच्यते चेत् कस्य स्मरणं भवति, घटत्वस्य स्मरणं भवति, घटत्वस्य स्मरणं भवति। गौ इति उच्यते चेत् गोत्वस्य स्मरणं भवति, जाति भवति, जाति भवति। तत्र गौ इति व्यक्तिः नास्ति, तत् कर्तुं न शक्यते। एवं चेत् लक्षगावः सन्ति चेत् एकस्य गौ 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 इति वक्तव्यं भवति, तत्तु वक्तुं न शक्यते, महद्गौरवं भवति। तेन कारणेन गोत्वम् इति धर्मं स्वीकृत्य, गोत्वम् इति जातिं स्वीकृत्य वयं व्यवहारं कुर्मः। तर्हि घटः इत्युच्यते, तेन तत् घटेन सह समवेतमस्ति घटत्वम्। अर्थात् घटतः अभिन्नमस्ति, तदेव उक्तं। तत्र पश्यतु, घट